हरिः ओम् नमः सर्वेभ्यः। भाषापाकः द्वितीयः इत्यस्य अद्य 12 पाठः। येनाक्षरसमाम्नयमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। समासप्रकरणस्य अध्ययनं प्रचलत् अस्ति। तत्र अद्यतनपाठे अधीयमानाः लेखाः सरलाः एव विद्यन्ते, परन्तु एतेषु लेखेषु बहूनां नूतनानां सूत्राणां निर्देशः कृतः अस्ति। आहत्य प्रायेण 40 नूतनानि सूत्राणि अद्य ज्ञेयानि। प्रारभामहे। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानयोः 4,150-पंचाधिकशततमयोः लेखयोः सः इति शब्दस्य विषये केचन नियमाः प्रोक्ताः वर्तन्ते। एतयोः लेखयोः मिलित्वा एव अत्र अध्ययनं कुर्मः। तत् किमर्थमिति चेत् युष्माकं पुस्तके केषुचन स्थलेषु एकम् एव विषयं स्वीकृत्य तस्य उपस्थापनं द्वयोः लेखयोः मध्ये मिलित्वा कृतं दृश्यते। एते सर्वेपि लेखाः पूर्वं सम्भाषणसन्देशे प्रकाशिताः। तत्र लेखानां लघुत्वं भवेत्, लघुलेखाः एव भवेयुः इति हेतुना कुत्रचित् विषयस्य द्वयोः लेखयोः विभाजनं कृतमासीत्। परन्तु इदानीम् अध्ययनसमये तु एतादृशयोः द्वयोः लेखयोः अपि मिलित्वा एव अध्ययनं वरम्। अतः अत्र अद्यतनपाठे अग्रे अपि केषुचन स्थलेषु आवश्यकं चेत् एतादृशयोः लेखयोः मिलित्वा अध्ययनं कुर्मः। तत्र एतयोः लेखयोः मध्ये आदौ सः इति शब्दस्य विषये केचन विशिष्टाः नियमाः प्रतिपादिताः वर्तन्ते। आदौ तु अस्माकं सर्वेषाम् अपि मनसि स्पष्टरूपेण विद्यमानः विषयः सः इति अव्ययसंज्ञकः शब्दः। तस्मिन् विषये किञ्चित् उक्तमस्ति। चादयो सत्त्वे इत्यस्मिन् सूत्रे विद्यमानः चादिगणः, अस्मिन् गणे सः इति शब्दस्य ग्रहणं क्रियते। अनेन सूत्रेण अस्य आदौ निपातसंज्ञा तदनन्तरम् अव्ययसंज्ञा भवति। सः इति शब्दस्य योगे तृतीया विभक्तिः उपयुज्यते इति अपि सर्वैः ज्ञायते। सह युक्ते अप्रधाने इति सूत्रम्। यथा पुत्रेण सह पिता गच्छति इति प्रयोगः भवति। तत्र वस्तुतः तु गमनक्रियायाः कर्ता कः इति वदामश्चेत्, इति पृच्छामश्चेत् पिता अपि गच्छति, पुत्रः अपि गच्छति, अतः उभयोः अपि कर्तृत्वमस्ति। परन्तु तत्र गच्छति इति क्रियापदस्य वचनं नो चेत् पुरुषः तु पिता इत्येतं कर्तृपदम् एव अनुसरति। इत्युक्ते पुत्रेण सह पिता गच्छति, पुत्रैः सह पिता गच्छति, मया सह पिता गच्छति। अतः अत्र पुत्र इत्यस्य कर्तृकत्वम् अप्रधानम् अस्ति इति उच्यते। क्रियापदं तु प्रधानकर्तृसदृशम् एव प्रयुज्यते। अतः अत्र पुत्र इत्यस्य गौणकर्तृत्वम् अप्रधानकर्तृत्वमस्ति इति स्वीकृत्य सह युक्ते अप्रधाने अप्रधानः कर्ता यत्र अस्ति तत्र सह शब्दस्य योगे तृतीया विभक्तिः भवति इति सूत्रेण अत्र तृतीया विभक्तिः प्रयुज्यते। सः इत्येव शब्दः कुत्रचित् गतिसंज्ञकः अपि स्वीक्रियते। संस्कृतव्याकरणे यथा अव्ययम् इति एका संज्ञा, उपसर्गः इति अपरा संज्ञा, कर्मप्रवचनीयः इति काचित् संज्ञा अस्माभिः पूर्वं दृष्टा, तथैव तस्मिन्नेव प्रकरणे गतिः इति काचित् संज्ञा तत्र पाठिता अस्ति। केषाञ्चन शब्दानां विशिष्टेषु अर्थेषु गतिः इति संज्ञा भवति,
गमनक्रियया अस्य कोऽपि सम्बन्धः नास्ति। गतिः इति व्याकरणविशिष्टा एका संज्ञा। तत्र साक्षात् प्रभृतीनि च इत्यस्मिन् सूत्रे विद्यमानः साक्षात् प्रभृतिगणः, तस्मिन् गणे अपि सः इति शब्दस्य ग्रहणं स्थापनं कृत्वा सः इति शब्दस्य अनेन सूत्रेण कृ इति धातोः योगे गतिसंज्ञा भवति। अतः सः इत्यस्य शब्दस्य करोति इत्यनेन सह प्रयोगं कृत्वा सः करोति इति शब्दः सिद्ध्यति। यथा प्रकरोति, उपकरोति इत्यत्र उपसर्गस्य उदाहरणानि अस्माभिः ज्ञायन्ते, तथैव सः करोति इत्यत्र सः इत्यस्य गतिसंज्ञां कृत्वा अस्य प्रयोगस्य साधुत्वं ज्ञाप्यते। कुत्रचित् कृदन्तरूपेषु सः इति शब्दः उपपदरूपेण अपि स्वीक्रियते। उपपदम् इत्युक्ते कृदन्तरूपेषु धातोः पूर्वं यः शब्दः विद्यते, यथा कुम्भकारः इत्यत्र कुम्भ इति शब्दः, भयङ्करः इत्यत्र भयम् इति शब्दः, एतादृशाः शब्दाः कृदन्तप्रक्रियायाम् उपपदनाम्ना ज्ञायन्ते। तादृशमेव सः इति शब्दस्य कुत्रचित् उपपदरूपेण प्रयोगं कृत्वा तत्र भिन्नाः कृत्प्रत्ययाः भवितुम् अर्हन्ति। सः करोति इति शीलम् अस्य, सः सहकारी इति उच्यते। सः चरति, सः चरः, तत्र अच इति प्रत्ययः अस्ति। सः अजायत इति सहजः ड प्रत्ययः अस्ति। सः वसनं, सहवासः घञ् प्रत्ययः अस्ति। अत्र एतेषु सर्वेषु उदाहरणेषु सः इति पूर्वपदं, तत्र भिन्नः धातुः अस्ति। सः करोति इत्यत्र कृ इति धातुः अस्ति। सः चरति, सः चरः इत्यत्र चर इति धातुः अस्ति। अनेन प्रकारेण भिन्नः धातुः, तत्र अग्रे भिन्नः कृत् प्रत्ययः, सर्वमपि अत्र दर्शितम् अस्ति। एतस्य सर्वस्य चिन्तनं कृत्वा तदनन्तरं युष्माकं पुस्तके एकः विशिष्टः विषयः प्रतिपादितः अस्ति। अद्यतनकाले लौकिकसंस्कृते सः प्राध्यापकः, सः दिग्दर्शकः, सः कार्यकर्ता, सः निर्देशकः इति ये भिन्नाः आधुनिकशब्दाः प्रयुक्ताः दृश्यन्ते, एते सर्वे शब्दाः प्राचीनवैयाकरणैः न प्रयुक्ताः। अतः एतेषां सर्वेषां शब्दानां साधुत्वज्ञापनं सूत्रैः सरलरूपेण न सम्भवति इति कश्चन बिन्दुः तत्र उपस्थापितः अस्ति। तत्र एतेषु सर्वेषु शब्देषु इत्युक्ते सः दिग्दर्शकः, सः प्राध्यापकः, एतेषु सर्वेषु विद्यमानः यः सः शब्दः, तस्य सहायकः इति अर्थं स्वीकृत्य तत्र कश्चन समासः क्रियते, तेन च अन्तिमं रूपं वैयाकरणाः अद्यतनकाले साधयन्ति। अतः सहायकः प्राध्यापकः सः प्राध्यापकः, सहायकः निर्देशकः सः निर्देशकः, अनेन प्रकारेण अत्र व्युत्पत्तिः दीयते। परन्तु अस्मिन् सन्दर्भे पाणिनिना विरचितानि व्याकरणे अष्टाध्याय्यां विद्यमानानि कानिचन सूत्राणि स्वीकृत्य एतेषां सूत्राणाम् आधारेण सः प्राध्यापकः सः निर्देशकः इत्येतादृशानाम् आधुनिकशब्दानां सिद्धिः सम्भवेत् वा इति किञ्चित् चिन्तनम् अपि अत्र पञ्चोत्तरशततमे लेखे कृतं दृश्यते। अन्ते तु अयमेव निर्णयः, प्राचीनैः प्रयुक्तानां सूत्राणाम् आधारेण अत्र स्पष्टरूपेण व्युत्पत्तिः न सम्भवति। अतः सः प्राध्यापकः इत्यस्य विग्रहः सहायकः प्राध्यापकः इति करणीयः इत्येव तत्र अन्तिमम् उत्तरम्, अन्तिमः निर्णयः। परन्तु एतस्मात् निर्णयात् पूर्वं पाणिनिना प्रयुक्तैः निर्मितैः निर्दिष्टैः उक्तैः सूत्रैः अस्य शब्दस्य व्युत्पत्तिः भवेत् वा इति किञ्चित् तत्र चिन्तनम् अपि कृतं वर्तते। त्रीणि सूत्राणि स्वीकृत्य एतेषां सूत्राणाम् आधारेण सः प्राध्यापकः इति शब्दः नैव सिद्ध्यति इति तत्र दर्शितम् अस्ति। तदपि पश्यामः। तत्र आदौ सः इति शब्देन सह बहुव्रीहि समासः यः सम्भवति,
पुत्रेण सह आगतः इत्यस्मिन् अर्थे सः पुत्रः इति बहुव्रीहि समासः कश्चन सम्भवति। तेन सहेति तुल्ययोगे इति तस्य सूत्रम्। तस्य सूत्रस्य आधारेण अत्र सः प्राध्यापकः इति शब्दस्य साधुत्वं भवितुम् अर्हति वा इति किञ्चित् आदौ चिन्तनं कृतमस्ति। तत्र तेन सहेति तुल्ययोगे अस्य सूत्रस्य कः अर्थः इति चेत् तुल्ययोगः इत्युक्ते समानकाले क्रिया यदि भवति, तुल्य इत्युक्ते समानकाल, समानकाले यदि क्रिया भवति, समानकाले कृता यदि क्रिया वर्तते, तर्हि तस्याः निर्देशार्थं तेन सहेति तुल्ययोगे इति सूत्रेण बहुव्रीहि समासः भवति। पुत्रेण सह आगतः, तत्र आगमनक्रिया पुत्रेण यस्मिन् समये क्रियते तस्मिन्नेव समये पित्रा अपि क्रियते। अतः पुत्रेण सह आगतः इत्यत्र सः पुत्रः पिता इति बहुव्रीहि समासान्तं पदं सः पुत्रः इति सिद्ध्यति। अनेनैव प्रकारेण सः प्राध्यापकः इति पदं सिद्ध्यति वा इति किञ्चित् चिन्तनमत्र कृतमस्ति। सः प्राध्यापकः इति शब्दस्य अनेन सूत्रेण यदि एतादृशः बहुव्रीहि समासान्तविग्रहः क्रियते चेत् प्राध्यापकेण सह समानकाले क्रियां करोति। प्राध्यापकेण सह आगच्छति, प्राध्यापकेण सह गच्छति, सः स प्राध्यापकः इति अर्थः भवेत्। अस्माभिः तु कः अर्थः इष्यते? सः प्राध्यापकः इत्युक्ते तस्मिन्नेव महाविद्यालये तस्याम् एव शालायां वा तेन प्राध्यापकेन सह सः अपि तत्र पाठनं करोति। तस्मिन् एव समये पाठनं करोति इति अर्थः नास्ति। तेन सह आगच्छति, तस्मिन् एव समये गच्छति इति कोऽपि अर्थः अत्र नापेक्षते। केवलम् एकस्मिन् एव महाविद्यालये तौ कार्यं कुरुतः इति अर्थः अस्ति। अतः पुत्रेण सह आगतः इत्यत्र यथा तेन सहेति तुल्ययोगे इति बहुव्रीहि समासः कृतः, तथा सः प्राध्यापकः इत्यस्य विषये कर्तुं न शक्यते इति अत्र प्रथमस्य सूत्रस्य विषये समाधानम्। तदनन्तरं तस्यैव सूत्रस्य विषये किञ्चित् अग्रे उक्तमस्ति। वस्तुतस्तु तेन सहेति तुल्ययोगे इत्यस्मिन् सूत्रे तुल्ययोगः इत्युक्ते समानकाले कृता क्रिया इति यः सन्दर्भः वर्तते, सः केवलं प्रायिकः सन्दर्भः अस्ति। इत्युक्ते केषुचन स्थलेषु तुल्ययोगं विना अपि सः शब्दस्य बहुव्रीहि समासे प्रयोगः कृतः दृश्यते। एतत् सर्वं तत्र काशिकायामपि निर्दिष्टमस्ति। प्रायिकं, प्रायिकम् इत्युक्ते मोस्ट्लि ऑकरिंग बट नॉट ऑलवेज। प्रायिकं तुल्ययोगे इति विशेषणं, तुल्ययोगे इति यः सन्दर्भः, सः सः शब्दस्य बहुव्रीहि समासे बहुत्र आगच्छति परन्तु सर्वत्र अस्ति इति न इति आशयः। अतः प्रायिकं तुल्ययोगे इति विशेषणम् अन्यत्र अपि समासः दृश्यते इति अत्र काशिकायां निर्देशः कृतः अस्ति। कः अर्थः? कुत्रचित् सः इति शब्दस्य विद्यमानः इति अर्थः अपि स्वीक्रियते। मूलरूपेण तु तुल्ययोगः इति अर्थः, परन्तु तद्वचनं प्रायिकम्, अतः कुत्रचित् विद्यमानः एक्सिस्ट्स् इति अपि अर्थः तत्र स्वीक्रियते। अस्य व्याख्याने किम् उदाहरणं दत्तमस्ति? कर्म विद्यमानं यस्य सः सकर्मकः। सकर्मकः इति बहु प्रसिद्धः शब्दः कथं सिद्ध्यति? कर्म विद्यमानं यस्य इति अर्थे अस्य शब्दस्य सिद्धिः दीयते। अनेन प्रकारेण सः प्राध्यापकः इति शब्दः सिद्ध्यति वा इति पृच्छामश्चेत् पुनरेकवारं कर्म विद्यमानं यस्य सः इति सकर्मकः, तथैव प्राध्यापकः विद्यमानं यस्य सः इति सप्राध्यापकः इति कश्चन विग्रहः भवेत्। अस्माभिः तत्तु न इष्यते। अस्माभिः प्राध्यापकेन सह तस्मिन्नेव विद्यालये कार्यं करोति इति सरलः अर्थः अपेक्षते। अतः अत्रापि तुल्ययोगे इत्यस्य स्थाने विद्यमानः इति भिन्नः अर्थः स्वीक्रियते चेदपि न काचित् गतिः अत्र सः प्राध्यापकः इति शब्दः नैव सिद्ध्यति। तत्र तृतीयम् एकम् उदाहरणं दत्तमस्ति। षष्ठाध्यायस्य तृतीये पादे एकं सूत्रं वर्तते।
समानस्य छन्दसि अमूर्धप्रभृत्युदर्केषु इति किञ्चन सूत्रमस्ति। अस्य सूत्रस्य अर्थः नापेक्षितः, परन्तु अस्य सूत्रस्य विषये एकः बिन्दुः ज्ञेयः। अस्य सूत्रस्य योगविभागं कृत्वा, इत्युक्ते समानस्य इति शब्दस्य किञ्चित् पृथक्करणं कृत्वा समानस्य इति तत्र भिन्नं सूत्रं रचयित्वा पक्षेन समानः सपक्षः इति कश्चन समासः तत्र कृतः दृश्यते। समानस्य छन्दसि अमूर्ध प्रभृत्युदर्केषु इत्यत्र समानस्य इति पृथग् रूपेण सूत्रं स्वीकृत्य समान शब्दस्य तत्र प्रक्रियायां स आदेशं कृत्वा सपक्षः, पक्षेन समानः सपक्षः, जस्ट लाइक अ पक्ष, सो सपक्ष, पक्षेन समानः सपक्षः, पक्षेण इति भवेत्, टाइपिंग मिस्टेक, पक्षेण समानः सपक्षः इति अत्र शब्दः सिद्ध्यति। अनेनैव प्रकारेण प्राध्यापकेन समानः, प्राध्यापकः यादृशं कार्यं करोति, पाठनं करोति, ग्रेडिंग करोति, रिसर्च करोति, यादृशं कार्यं करोति तादृशमेव कार्यम् अन्यः कोऽपि करोति, प्राध्यापकेन समानः। अनेन प्रकारेण अत्र सः प्राध्यापकः शब्दः सिद्ध्येत् वा इति प्रश्ने कृते तादृशमपि कर्तुं न शक्यते, यतः अत्र अस्मिन् सूत्रे सः इति शब्दः नास्ति, अपि तु समान इत्यस्य स इति आदेशः कृतः अस्ति। अतः प्राध्यापकेन समानः इत्यस्मिन् अर्थे स प्राध्यापकः इति शब्दः सिद्ध्येत्, न हि सः प्राध्यापकः इति। अनेन प्रकारेण अत्र अस्मिन् पाठे त्रयाणां सूत्राणां चिन्तनं कृत्वा एतैः सर्वैः अपि सूत्रैः सः प्राध्यापकः इति शब्दस्य सिद्धिः सम्यक् रूपेण नैव सम्भवति इति विचिन्त्य, इति दृष्ट्वा, इति निर्णीय अन्ते सः प्राध्यापकः इत्यस्य कथं विग्रहः करणीयः इति चेत् सहायकः प्राध्यापकः इत्यत्र सहायकशब्दस्य सः भावः निपात्यते इति उक्त्वा सहायकः प्राध्यापकः सः प्राध्यापकः, अनेनैव प्रकारेण सहायकः निर्देशकः सः निर्देशकः इति रूपाणां साधुत्वं वक्तुं शक्यते इति अत्र आशयः अस्ति। अनेनैव प्रकारेण भवतां पुस्तके पाठितस्य चतुरधिकशततमस्य तथा च पञ्चाधिकशततमस्य अपि पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः षडधिकशततमः पाठः भिन्नेषु स्थलेषु कुत्रचित् समासेषु कुत्रचित् तद्धितप्रक्रियायां कुत्रचित् कृदन्तप्रक्रियायां सः इति शब्दस्य कुत्रचित् समान इति शब्दस्य स इति आदेशः कथं भवति अस्मिन् विषये भिन्नानां नियमानां प्रतिपादनं करोति। तत्र अष्टाध्याय्यां षष्ठाध्यायस्य तृतीयपादे 6378 इत्यस्मात् आरभ्य अत्र निर्दिष्टमस्ति। 6378 इत्यस्मात् सहस्य सहा संज्ञायाम् इत्यस्मात् आरभ्य 6389 दृग्दृशवतुषु इत्येतेषु सर्वेषु अपि सूत्रेषु सः इति शब्दस्य स आदेशः, तदनन्तरं समान इति शब्दस्य अपि स आदेशः इति कृतः दृश्यते। एतेषां सर्वेषाम् अपि सूत्राणां निर्देशः तथा च तैः निर्मितस्य एकैकस्य शब्दस्य अध्ययनं तत्र भवतां पुस्तके कृतम् अस्ति। क्रमेण पश्यामः, सूत्राणां विस्तरेण अर्थः नापेक्ष्यते, केवलं सूत्रेण कः शब्दः सिद्ध्यति इत्यस्यैव ज्ञानम् अत्र पर्याप्तम्।
तत्र प्रथमः शब्दः सचक्रम् इति। चक्रेण युगपत् इति तत्र विग्रहः दीयते। समासानाम् इत्युक्ते समस्तपदानां विग्रहः विशिष्टरूपेण एव दातव्यः। तत्र चक्रेण युगपत् सचक्रम् इति वक्तव्यम्। अव्ययं विभक्ति समीप समृद्ध्यर्थ इत्यनेन सूत्रेण अत्र अव्ययीभावसमासः सिद्ध्यति। अतः सचक्रम् इति अव्ययमस्ति। अव्ययीभावे चाकाले इति सूत्रेण सः इति शब्दस्य स आदेशः अत्र भवति। वस्तुतस्तु समासः सः इत्यनेन भवति। चक्रेण युगपत् सः प्लस् चक्र सः इत्यस्य स आदेशः भवति। इदं सूत्रं 6381 अव्ययीभावे चाकाले। सूत्रस्य अध्ययनं नापेक्षते, तथापि दर्शयामि, सरलमस्ति। अव्ययीभावे समासे सहस्य स इति आदेशः भवति। तादृशमेव सरलः एव अर्थः सर्वेषामपि सूत्राणाम्। अतः अर्थः सरलरूपेण ज्ञायेत, आवश्यकस्तु नास्ति। तृणम् अपि अपरित्यज्य, तस्यैव सूत्रस्य अन्यदुदाहरणम्। तृणम् अपि अपरित्यज्य इत्यस्मिन् अर्थे अपि सः तृणम् इति स्थिते सः इति शब्दस्य पुनरेकवारं स आदेशः भवति। अत्र साकल्यार्थे सः शब्दः प्रयुक्तः अस्ति। सः इति शब्दस्य अव्ययीभावसमासे भिन्नेषु भिन्नेषु अर्थेषु प्रयोगः भवति। तत्र साकल्यार्थे अत्र अव्ययीभावसमासे कृते सः इति शब्दस्य तेनैव सूत्रेण स इति आदेशः भवति। अत्र सिद्धान्तकौमुद्यां दर्शितं वर्तते उदाहरणं सत्तृणम् इति। तृणम् अपि अपरित्यज्य अस्ति सत्तृणम् इति उदाहरणम् अत्र सिद्धान्तकौमुद्यां दत्तमस्ति। तत्र सत्तृणम् इति अनेन सूत्रेण अव्ययीभावे चाकाले इति सूत्रेण सः इत्यस्य स आदेशे कृते रूपं सिद्ध्यति। तृतीयः शब्दः सक्षत्रम्। सः अपि तत्र अव्ययीभावे चाकाले इति सूत्रे निर्दिष्टः अस्ति। क्षत्राणां सम्पत्तिः सक्षत्रम् इति तत्र विग्रहः दीयते। सम्पत्त्यर्थे, सम्पत्तिः इत्युक्ते अनुरूपः, सम्पत्ति वेल्थ इति न, अनुरूपः इति अर्थः। सम्पत्त्यर्थे अनुरूपार्थे अत्र अव्ययीभावसमासः क्रियते। तदेव सूत्रं पुनरेकवारं सः इत्यस्य अव्ययीभावे चाकाले इति सूत्रेण स इति आदेशः भवति। अनेन प्रकारेण एतेषु त्रिषु उदाहरणेषु अव्ययीभावसमासे त्रिषु भिन्नेषु अर्थेषु आदौ तु युगपत् इत्यस्मिन् अर्थे, तदनन्तरम् अपरित्यज्य साकल्यम् इत्यस्मिन् अर्थे, तदनन्तरं सम्पत्ति आनुरूप्यम् इत्यस्मिन् च अर्थे सः इति शब्दस्य प्रयोगं कृत्वा तस्य स इति आदेशे कृते अन्तिमम् अव्ययं समस्तपदं सिद्ध्यति। तत्र युष्माकं पुस्तके दत्तम् अग्रिमम् उदाहरणं पुत्रेण सह वर्तते सपुत्रः। इदानीं पूर्वस्मिन् लेखे अपि अस्माभिः दृष्टं तेन सहेति तुल्ययोगे इति सूत्रेण अत्र बहुव्रीहि समासः भवति। युगपत्कालिकक्रिया एकस्मिन्नेव समये क्रिया भवति। यदा यस्मिन् काले पुत्रः वर्तते तस्मिन्नेव काले पिता वर्तते। पुत्रेण सह वर्तते सपुत्रः पिता इति तत्र सपुत्रः इति बहुव्रीहि समासान्तशब्दः सिद्ध्यति। तत्रापि पुत्रेण सह वर्तते इत्यत्र आदौ सः प्लस् पुत्र इति स्थिते वोपसर्जनस्य इम्मीडियेट्ली नेक्स्ट सूत्रम् अत्र द्रष्टुं शक्यते। अव्ययीभावे चाकाले इत्यस्मात् अनन्तरं वोपसर्जनस्य अनेन सूत्रेण सः इत्यस्य स आदेशः भवति। तदनन्तरं सकर्मकः इति शब्दः अपि पूर्वस्मिन् लेखे दृष्टः। विद्यमानं कर्म यस्य सः इत्यत्र तेन सहेति तुल्ययोगे इति सूत्रे तुल्ययोगे इति वचनं प्रायिकम् इत्युक्ते भिन्नेषु अर्थेषु अपि समासः सम्भवति इति काशिकायां विद्यमानं निर्देशं स्वीकृत्य विद्यमानं कर्म यस्य सः अस्मिन् अर्थे सकर्मकः इति शब्दः सिद्ध्यति। सहस्य सह संज्ञायां, सकर्मक इति संज्ञा अस्ति, अतः सहस्य सह संज्ञायां 6378 संज्ञा निर्माणार्थं सह इत्यस्य स आदेशः भवति। नो चेत् उपसर्जनस्य समासे अप्रधानः यः पदार्थः तस्य अपि सह
इत्यस्य स इति आदेशः भवति। अनेन प्रकारेण अत्र सः इत्यस्य स आदेशे कृते रूपं सिद्ध्यति। सोदरः इति अन्यः शब्दः। समानम् उदरं यस्य सः सोदरः, ब्रदर born from the same uterus, समानम् उदरं यस्य सः सोदरः इत्यत्रापि तेन सहेति तुल्ययोगे तदेव सूत्रं तुल्ययोगस्य प्रायिकवचनात् तद्भिन्ने अपि अर्थे समानम् इत्यस्मिन् अर्थे सः इति शब्दः तत्र प्रयुज्यते। अतः सः उदर इति स्थिते पुनरेकवारं वोपसर्जनस्य इति सूत्रेण सः इत्यस्य सभावे कृते सोदरः अनेन सूत्रेण विकल्पेन रूपं भवति। अतः सहोदरः प्रचलितः शब्दः, अयमपि शब्दः अत्र सिद्ध्यति। अग्रे पाठितः शब्दः अस्ति सन्तोषेण सह ससन्तोषः इति कश्चन शब्दः। प्रायेण बहुभिः ज्ञायेत। पुनरेकवारं तेन सहेति तुल्ययोगे इत्येव सूत्रम्। अतः युगपत्कालिकक्रियायोगे अत्र बहुव्रीहि समासः उच्यते। वोपसर्जनस्य इति तेनैव सूत्रेण सः इत्यस्य स आदेशः। अत्र सर्वेषु अपि उदाहरणेषु तत्र त्रयः सोपानाः सन्ति। आदौ तु वाक्यं लेखनीयं। समानम् उदरं यस्य सः सन्तोषेण सह विद्यमानं कर्म यस्य सः, तदनन्तरं सः प्लस समथिंग इति लेखनीयं। तदनन्तरं सः इत्यस्य स आदेशः करणीयः। अतः अत्रापि सन्तोषेण सह, तत्र सः इति पूर्वपदं सन्तोष इति उत्तरपदं, सः इत्यस्य स आदेशे कृते स सन्तोषः रामः इत्युक्ते सन्तोषेण सह गच्छति रामस्य विशेषणं बहुव्रीहि समासेन निर्मितः शब्दः स सन्तोषः रामः इति अत्र आशयः। अत्र ससन्तोष इति शब्दः कुत्रचित् अव्ययरूपेण क्रियाविशेषणरूपेण अव्ययीभावसमासेन अपि सिद्ध्यति। स सन्तोषं गच्छति इति अपि प्रयोगः दृश्यते। तत्रापि पूर्वम् अस्माभिः यथा दृष्टं तथैव अव्ययीभावसमासं कृत्वा तदनन्तरं सः इत्यस्य स आदेशः भवितुम् अर्हति। अग्रे विद्यमानः शब्दः समानः पक्षः यस्य सः सपक्षः। अत्र अनेकमन्यपदार्थेति बहुव्रीहि समासः भवति। समानस्य छन्दस्य मूर्धप्रभृत्युदर्केषु इत्यत्र योगविभागं कृत्वा समान इति शब्दस्य स आदेशे कृते अत्र रूपं सिद्ध्यति। एतत् सर्वं पूर्वस्मिन् लेखे अपि मया पाठितमासीत्। समानस्य इति योगविभागः इत्युक्ते पृथक् सूत्रं तत्र कर्तव्यम्। तदनन्तरं समानः पक्षः यस्य सः इति विग्रहे सति अनेन सूत्रेण समान इत्यस्य स इति आदेशः करणीयः। वस्तुतः अस्य सूत्रस्य कः अर्थः? छन्दसि इत्युक्ते वेदेषु समान इति शब्दस्य कुत्रचित् स आदेशः भवति। परन्तु अस्माभिः अयं शब्दः वेदानां कृते न साधनीयः, अपि तु लौकिकसंस्कृतस्य कृते अस्य सिद्धिः द्रष्टव्या। अतः समानस्येति तत्र योगविभागः करणीयः इति व्याख्यानेषु उक्तमस्ति। समानस्येति पृथक् सूत्रं तत्र कर्तव्यम्। अस्य सूत्रस्य साहाय्येन समान इति शब्दस्य स इति आदेशे कृते समानः पक्षः यस्य सः इत्यत्र सपक्षः इति रूपम् अपि अत्र सिद्ध्यति। इतोपि केचन शब्दाः भवतां पुस्तके वर्णिताः वर्तन्ते। समानः वर्णः यस्य सः सवर्णः। अत्रापि बहुव्रीहि समासः। ज्योतिर्जनपद रात्रिनाभिनाम गोत्र रूपस्थान वर्णवयो वचन बंधुषु इति अत्र समान शब्दस्य स आदेशः क्रियते। 6385 अत्र अस्ति। अत्र किमपि विशेषं नास्ति। अस्मिन् प्रकरणे विद्यमानैः भिन्नैः सूत्रैः सः इत्यस्य स तथा समान इत्यस्य स इति आदेशः कथं भवति, अस्य बहूनि उदाहरणानि तत्र सङ्कलितानि सन्ति। एतानि उदाहरणानि, तेषां विग्रहः तथा च केन सूत्रेण परिवर्तनं भवति तत्सर्वं सम्यक् रूपेण स्मरणे स्थापनीयम्। तद्विहाय सूत्राणाम् अर्थः नापेक्षते। अतः समानः वर्णः यस्यः सः सवर्णः इति स्मरणे भवेत्। अत्र बहुव्रीहि समासः अस्ति अनेकमन्यपदार्थे इति स्मरणे भवेत्।
तत्र ज्योतिर्जनपद इति सूत्रेण समान इत्यस्य स आदेशः भवति इति स्मरणे भवेत्। तद्विहाय अन्यत् किमपि स्मरणे नास्ति चेदपि न दोषाय। अग्रिमः शब्दः समानः ब्रह्मचारी सब्रह्मचारी। कर्मधारय समासः अस्ति, विशेषणं विशेष्येण बहुलम् इति सूत्रेण अस्य सिद्धिः भवति। चरणे ब्रह्मचारिणी 6386 इति सूत्रम्। अगेन इमीडिएटली नेक्स्ट वन, ज्योतिर्जनपद इत्यस्मादनन्तरं चरणे ब्रह्मचारिणी इति सूत्रम्। अनेन सूत्रेण समानः ब्रह्मचारी स ब्रह्मचारी इति शब्दः सिद्ध्यति। एतानि सर्वाणि समासस्य उदाहरणानि अस्माभिः दृष्टानि। इदानीं कुत्रचित् तद्धितप्रक्रियायां कृदन्तप्रक्रियायाम् अपि समान इत्यस्य स आदेशः सम्भवति। तस्य कानिचन उदाहरणानि अत्र वर्तन्ते। समाने तीर्थे वासी stays in the house of same guru. समाने तीर्थे वासी इत्यस्मिन् अर्थे, समाने तीर्थे वासी इत्यस्मिन् अर्थे तीर्थ इति शब्दात् यत इति प्रत्ययः भवति। समान प्लस तीर्थ प्लस यत इति स्थिते तीर्थे ये इति सूत्रम, द इमीडिएट नेक्स्ट वन, तीर्थे ये इति सूत्रम। अनेन सूत्रेण तीर्थ शब्दात् य प्रत्ययः भवति चेत् समानस्य स इति आदेशः भवति। So you basically bring the correct anuvrittis and the sutra meaning will be extremely clear. So तीर्थे ये इति सूत्रेण यत् प्रत्ययान्त तीर्थ शब्दे परे समान इत्यस्य स आदेशे कृते सतीर्थ्य, सो तीर्थ प्लस य विल बी तीर्थ्य, समान इत्यस्य स इति भवेत्, सतीर्थ्य इति रूपं भवति। अनेनैव प्रकारेण समानोदरे शयितः सोदर्यः, तत्र तद्धित प्रकरणे तस्मादेव अनन्तरं विद्यमानं सूत्रं समानोदरे शैत ओचोदात्तः इति सूत्रेण समानोदर इत्यस्मात् शब्दात् यत प्रत्ययः, these are consecutive sutras 44107 44108, समानोदरे शैत ओचोदात्तः इति सूत्रेण समानोदर शब्दात् यत प्रत्ययः ततः विभाषोदरे, अगेन इमीडिएट नेक्स्ट सूत्रम, तीर्थे ये इत्यस्मात् अनन्तरं विभाषोदरे, विभाषोदरे इति सूत्रेण समान शब्दस्य विकल्पेन स आदेशः, अतः सोदर्यः बन्धुः समानोदर्यः इति अपि शब्दः तत्र सिद्ध्यति। अंतिमम् उदाहरणं समानः दृश्यते, लुक्स सिमिलर, समानः दृश्यते सदृशः, बहु प्रचलितः शब्दः सदृशः। अयं शब्दः कृदन्त प्रक्रियया सिद्ध्यति। त्यदादिषु दृशो नालोचने कैश्च इत्यस्मिन् इत्युक्ते कृदन्त प्रकरणे विद्यमाने अस्मिन् सूत्रे समानान्ययोश्चेति वक्तव्यम् इति वार्तिकेन समान इति उपपदस्य उपस्थितौ दृशधातोः कै प्रत्यये कृते दृग्दृशवतुषु, द लास्ट सूत्र ऑफ आवर लिस्ट, दृग्दृशवतुषु इति सूत्रेण समान इत्यस्य स आदेशे कृते अंतिमं रूपं सिद्ध्यति। अनेन प्रकारेण अस्मिन् लेखे पुनरेकवारं पश्यामः, अस्मिन् लेखे सचक्रं सतृणं सक्षत्रं सपुत्रः, तदनन्तरं सकर्मकः सोदरः ससन्तोषः, तत्र ससन्तोषम् इति अपि सपक्षः, तदनन्तरं सवर्णः सब्रह्मचारी सतीर्थ्यः सोदर्यः सदृशः इत्येते सर्वेऽपि शब्दाः परिगणिताः सन्ति। एतेषां सर्वेषामपि शब्दानां विषये किं किं स्मर्तव्यमिति चेत्, फर्स्ट विग्रहः, सेकेंड समासः अस्ति वा तद्धितान्तः अस्ति वा कृदन्तम् अस्ति, थर्ड केन सूत्रेण आदेशः भवति, सः इत्यस्य स आदेशः केन सूत्रेण, समान इत्यस्य स आदेशः केन सूत्रेण। अत्र भवतां पुस्तके विद्यमानस्य षडधिकशततमस्य पाठस्य अध्ययनं समाप्तम्।
भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 8सप्तत्यधिकशततमः पाठः सः पूर्वपदस्य बहुव्रीहिसमासस्य विषये किञ्चित् प्रतिपादयति। तत्र तेन सहेति तुल्ययोगे इति सूत्रं बहुवारं पूर्वेषु अपि लेखेषु अस्माभिः दृष्टं। तेन सहेति तुल्ययोगे इति सूत्रेण तुल्ययोगः युगपत्कालिकक्रिया अस्ति चेत् सः इति पूर्वपदस्य उपस्थितौ बहुव्रीहिसमासः भवति। पुत्रेण सह पिता सपुत्रः पिता इति अत्र उदाहरणम्। अत्र अस्मिन् सन्दर्भे ले कश्चन विशेषः ज्ञेयः। सः पूर्वपद बहुव्रीहिसमासे सपुत्रः इत्यत्र स इति शब्देन नो चेत् तत्र सः इति मूलशब्दः अस्ति तेन यस्य अर्थस्य निर्देशः भवति, यः अर्थः ध्वन्यते, सः एव अर्थः भिन्नैः कृत्प्रत्ययैः नो चेत् कुत्रचित् तद्धितप्रत्ययेन अपि वक्तुं शक्यः। The same meaning can be expressed in multiple ways. You can have bahuvrihi samasa. You can have a tadhita pratyaya to indicate that meaning. You can have a krut pratyaya to indicate that meaning. Anyadapi asti. Anena prakarena bahubhihi paddhatibhihi bahubhihi prakaraihi अत्र सपुत्रः इत्यत्र विद्यमानस्य स इत्यस्य सः इत्यस्य वा अर्थनिर्देशः भवितुम् अर्हति। तादृशं क्रियते चेत् तत्र पुनः सः पूर्वपद बहुव्रीहि समासः न करणीयः इति अत्र अस्य लेखस्य आशयः। विषयः तु सरलः अस्ति। You have multiple ways. Either you do the bahuvrihi samasa or you do the krudanta or you do the tadhitanta and you get the final word. परंतु एकवारं कृदन्तं क्रियते चेत् पुनः तदुपरि तत्र सः पूर्वपद बहुव्रीहि समासः नावश्यकः न करणीयः तादृशम् अनुचितमपि अस्ति इति सर्वम् अत्र उक्तमस्ति। उदाहरणं पश्यामः। सरलमेव सर्वं। कुशलम् अस्ति इति अस्माभिः वक्तव्यम्। वी आर फाइन और इट्स फाइन विद अस। कुशलम् अस्ति इत्यत्र सः पूर्वपद बहुव्रीहि समासः स्वीक्रियते चेत् कुशलेन सह वर्तते। कुशलमस्ति इत्युक्ते किं? कुशलेन सह वर्तते इति किञ्चित् वाक्ये परिवर्तनं कृत्वा सकुशल इति शब्दः सिद्ध्यति। रामः सकुशलः इति वक्तुं शक्यते। इत्युक्ते रामः कुशली अस्ति, रामस्य कुशलमस्ति, ही इज ओके डूइंग वेल इति अर्थः। रामः सकुशलः। नो चेत् सः एव अर्थः तद्धितसंज्ञकेन इनि प्रत्ययेन सह अपि निर्दिश्यते। कुशलम् अस्य अस्ति। कुशलम् अस्य अस्ति इत्यस्मिन् अर्थे कुशल शब्दात् इनि प्रत्यये कृते कुशली इति शब्दः सिद्ध्यति। रामः कुशली। सः एव अर्थः। रामः सकुशलः इत्युक्ते रामः कुशली। कुशल इत्येव शब्देन सह षष्ठी विभक्तेः प्रयोगः क्रियते चेदपि सः एव अर्थः। रामस्य कुशलम् इति वक्तुं शक्यते। युक्त इति शब्देन सह सः एव अर्थः। रामः कुशलयुक्तः अस्ति इति वक्तुं शक्यते। अतः एकम् एव अर्थं प्रतिपादयितुं भिन्नाः पद्धतयः सन्ति। रामः सः कुशलः, सेम् एस् रामः कुशली, रामस्य कुशलं, रामः कुशलयुक्तः। अतः वाक्ये एतासु सर्वासु एका एव पद्धतिः अवलम्बनीया इति अत्र स्पष्टीकृतमस्ति। दिस् इज प्रेटी ऑब्वियस, बट स्टिल दिस हैज बीन टोल्ड। एतेभ्यः काचित् एका पद्धतिः। एका इत्युक्ते भवतां मनसि यत्किमपि आगच्छति तादृशा पद्धतिः अत्र भवितुमर्हति। एकस्मिन् वाक्ये एका पद्धति, अपरस्मिन् वाक्ये अपरा पद्धति इत्यपि सर्वं कर्तुं शक्यते। परन्तु एकस्यैव शब्दस्य सिद्धौ आदौ कृत् प्रत्ययः, तदुपरि पुनः सः पूर्वपद बहुव्रीहि समासः इति न करणीयम्। अतः सकुशली, सो यू फर्स्ट डू कुशली and then you do a sa tena saheti tulya yoge and create sakushali. So sakushali iti prayogah न करणीयः। सकुशलः इति प्रयोगः भवेत्, कुशली इति प्रयोगः भवेत्। परन्तु सकुशली नो चेत् सकुशलयुक्तः एतादृशौ प्रयोगौ न कर्तव्यौ इति अत्र अस्मिन् लेखे प्रतिपादितम् अस्ति। तथैव अन्यानि अपि कानिचन उदाहरणानि दत्तानि सन्ति। अलङ्कारैः सह वर्तते
इत्यत्र सालङ्कारा कन्या इति प्रयोगः भवति। नो चेत् क्त प्रत्ययेन सह अलङ्कृता कन्या इति प्रयोगः भवति। परन्तु तत्र मिक्स् एण्ड् मैच् न करणीयः। सालङ्कृता कन्या, नो चेत् रथस्य विषये चिन्तनं कुर्मश्चेत् सालङ्कृतः रथः इति प्रयोगः तत्र न करणीयः। अयमेव बिन्दुः भिन्नैः भिन्नैः प्रकारे उक्तः अस्ति। रामः आनन्देन गतः इति वक्तुं शक्यते, रामः सानन्दं गतः इति वक्तुं शक्यते। अत्र केवलं विभक्तिप्रयोगः अस्ति, अत्र बहुव्रीहिसमासः अस्ति, परन्तु द्वयोः मेलनं कृत्वा रामः सानन्देन गतः इति शब्दप्रयोगः न करणीयः। अतः यत्र एकस्यैव अर्थस्य निर्देशार्थं बहवः पद्धतयः वर्तन्ते, तत्र एकस्याः पद्धत्याः अवलम्बनं कृत्वा अन्तिमं रूपं स्वीकर्तव्यं, तदुपरि पुनः अन्या पद्धतिः नावलम्बनीया इति अत्र आशयः। एतत् सर्वम् उक्त्वा अस्मिन् लेखे अन्ते कश्चन विषयः प्रतिपादितः अस्ति। रामः आनन्देन गतः तथा च रामः सानन्दं गतः इत्येतयोः वाक्ययोः यद्यपि अस्माभिः सरलरूपेण समानरूपेण प्रयोगः क्रियते, तथापि एतयोः वाक्ययोः मध्ये कश्चन सूक्ष्मः शाब्दबोधभेदः वर्तते. There is a minor difference in the meaning for the word anandena and the word sanandam. सः विषयः किञ्चित् अत्र निर्दिष्टः, उक्तः, चर्चितः अस्ति। रामः आनन्देन गतः इत्यत्र आनन्देन इति पदं व्यापारे अन्वेति। इत्युक्ते गमनक्रियायाः व्यापारः, यानचालनादि व्यापारः, तस्मिन् व्यापारे आनन्दः अस्ति इति निर्देशः करणीयः चेत् तत्र तृतीयया निर्देशः करणीयः, रामः आनन्देन गतः इति वक्तव्यम्। परन्तु यदि सानन्दम् इति शब्दः प्रयुज्यते, तर्हि तत्र आनन्दः फले अन्वेति। इत्युक्ते उत्तरदेशसंयोगः आनन्ददायी अस्ति इति तत्र आशयः भवति। इत्युक्ते आनन्देन गतः इत्यत्र आनन्देन इति शब्दस्य व्यापारे अन्वयः, सानन्दं गतः इत्यत्र सानन्दम् इति शब्दस्य फले अन्वयः इति कश्चन तत्र सूक्ष्मः भेदः। अनेनैव प्रकारेण उद्वेगेन गतः वर्सेस् सोद्वेगं गतः इत्यस्मिन् विषये अपि ज्ञेयम्। अयं सूक्ष्मः शाब्दबोधः अत्र भवतां पुस्तके अन्ते वर्णितः अस्ति। अनेन प्रकारेण अस्मिन् लेखे यत्र एकस्यैव शब्दस्य नो चेत् एकस्यैव अर्थस्य निर्देशार्थं बहवः प्रकाराः विद्यन्ते, तेषु एकस्मिन् स्थले एकः प्रकारः एव अवलम्बनीयः इत्यस्य भिन्नानि उदाहरणानि उक्त्वा अन्ते कश्चन सूक्ष्मः शाब्दबोधभेदः अपि वर्णितः अस्ति। अत्रैव भवतां पुस्तके विद्यमानः 8सप्तत्यधिकशततमः पाठः समाप्तः। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 81अधिकशततमः पाठः षष्ठीतत्पुरुषसमासस्य विषये किञ्चित् निषेधः तस्य कथं भवति इत्यस्मिन् विषये प्रतिपादयति। तत्र षष्ठीतत्पुरुषसमासः प्रायेण सर्वैः सुपरिचितः, सरलरूपेण बहुभिः वाक्येषु प्रयुज्यते। सीतायाः पतिः, सीतापतिः, राज्ञः पुरुषः, राजपुरुषः। षष्ठी इति तत्र द्वितीयाध्याये द्वितीयपादे विद्यमानं सूत्रम्। अनेन सूत्रेण षष्ठ्यन्तं सुबन्तं समर्थेन सुबन्तेन सह समस्यते. Any word in Shashti Vibhakti can undergo a samasa with any other word which is related to it. Shashti Tatpurusha Samasah Siddhyati. परन्तु अस्य षष्ठी तत्पुरुष समासस्य कुत्रचित् केषुचन विशिष्टस्थलेषु निषेधः कृतः दृश्यते। तत्र द्वितीयाध्यायस्य द्वितीयपादे विद्यमानम् एकादशं सूत्रम्
पूरणगुणसुहितार्थसदव्ययतव्यसमानाधिकरणेन इति सूत्रम् अनेन सूत्रेण केषुचन स्थलेषु षष्ठी तत्पुरुषसमासस्य निषेधः कृतः अस्ति। इत्युक्ते एतेषु स्थलेषु षष्ठी तत्पुरुषसमासः नैव भवति इति आशयः। इदानीम् अस्मिन् सूत्रे बहवः विषयाः प्रोक्ताः सन्ति, पूरण गुण सुहितार्थ सदव्यय इति सर्वं, परन्तु एतेषां चिन्तनम् अत्र नापेक्षते। अत्र केवलं गुण इति शब्दः हैलाइटेड् अस्ति, तस्यैव अध्ययनम् अत्र अपेक्षितम्। अतः अस्य सूत्रस्य गुण इत्यस्मिन् सन्दर्भे कः अर्थः इति चेत् गुणवाचकैः शब्दैः सह षष्ठी तत्पुरुषसमासः न भवति इति आशयः। गुणवाचकाः शब्दाः मधुरः, कटुः, आम्लः, शुक्लः, पीतः, हरितः, सुबन्तप्रकरणस्य अध्ययनसमये अस्माभिः अस्मिन् विषये चिन्तनं कृतमासीत्। एतादृशः गुणवाचकशब्दाः षष्ठी तत्पुरुषसमासे भागं नैव गृह्णन्ति इति आशयः। अतः ब्राह्मणस्य शुक्लः, शुक्लः इत्युक्ते शुक्लः दन्तः इति आशयः अस्ति। दन्तः इत्यस्य निर्देशार्थं शुक्लः इति शब्दः प्रयुज्यते। रिमेम्बर्, इन् द सुबन्त प्रकरणम् अस्माभिः किं दृष्टं? मधुरः इति शब्दः रसवाचकः अपि रसवत्वाचकः अपि। शर्करायाः रसः मधुरः, नो चेत् शर्करा मधुरा इति अपि वक्तुं शक्यते। अतः अहं मधुरं खादामि इति साधुप्रयोगः। तत्र मधुरम् इत्युक्ते मधुररसयुक्तं पदार्थम् इति अर्थः स्वीकर्तव्यः। अनेन प्रकारेण ब्राह्मणस्य शुक्लः इत्यत्र शुक्लवर्णयुक्तः पदार्थः, शुक्लवर्णयुक्तः दन्तः इति आशयः अस्ति। परन्तु अत्र ब्राह्मणस्य शुक्लः इत्यत्र ब्राह्मणशुक्लः इति न भवति। एवमेव काकस्य कृष्णं बर्हणं, तत्रापि काककृष्णम् इति न भवति। अतः गुणवाचकाः शब्दाः उत्तरपदरूपेण यत्र विद्यन्ते तत्र षष्ठी तत्पुरुषसमासः न भवति इति आशयः। परन्तु केषाञ्चन गुणवाचकशब्दानां विषये षष्ठी तत्पुरुषसमासः प्रयोगे कृतः दृश्यते, कविभिः शिष्टैः अपि कृतः दृश्यते। यथा अर्थस्य गौरवम् अर्थगौरवम् इत्यत्र गौरव ग्रेटनेस् इति गुणवाचकः शब्दः अस्ति। परन्तु अस्य शब्दस्य अर्थस्य इति षष्ठ्यन्तेन सह समासं कृत्वा अर्थगौरवम् इति शब्दः अवश्यं सिद्ध्यति। अस्य प्रयोगः अपि साहित्ये दृश्यते। उपमा कालिदासस्य भारवेरर्थगौरवं दण्डिनः पदलालित्यं माघे सन्ति त्रयो गुणाः। माघस्य विषये इदं वाक्यं सुप्रसिद्धमस्ति। भारवेः अर्थगौरवम् इति अर्थगौरवं शब्दः अत्र विद्यते। न च स्वीकृतम् अर्थगौरवं किरातार्जुनीये अपि अस्ति। अनेन प्रकारेण अर्थगौरवम् इति शिष्टैः कृतः प्रयोगः, तस्य समर्थनं कथं करणीयम् इति चेत् अस्मिन्नेव सूत्रे पूर्णगुणसुहितार्थ इति सूत्रे सिद्धान्तकौमुद्यामुच्यते अनित्यः गुणेन निषेधः। सरलः अर्थः, गुण इति शब्देन यः कोऽपि निषेधः अत्र कृतः अस्ति सः अनित्यः अस्ति। नित्यं तादृशः निषेधः भवति इति न, बहुषु स्थलेषु भवति परन्तु कुत्रचित् नैव भवति। अतः अनित्यः अयं निषेधः। किं प्रमाणं? पाणिनिना स्वयमपि गुणवाचकशब्देन सह समासः कृतः अस्ति इति तत्र ज्ञापनम्। तदशिष्यं संज्ञा प्रमाणत्वात्, दिस् इस् टाइपो, इट शुड बी तदशिष्यं, तदशिष्यं संज्ञा प्रमाणत्वात् इति सूत्रे, in the verbatim phrase of this sutram, संज्ञा प्रमाण इति शब्दः षष्ठी तत्पुरुष समासेन सिद्ध्यति। संज्ञायाः प्रमाणं संज्ञा प्रमाणं, तत्र प्रमाण इति गुणवाचकः शब्दः अस्ति। अतः संज्ञायाः प्रमाणं संज्ञा प्रमाणम् इत्यत्र गुणवाचकशब्देन सह अवश्यं समासः स्वयं पाणिनिना कृतः दृश्यते। अतः अर्थगौरवं बुद्धिमान्द्यं, बुद्ध्याः मान्द्यं बुद्धिमान्द्यम्, एतादृशाः शब्दाः अवश्यं सिद्ध्यन्ति गुण इत्यनेन कृतः निषेधः। पूरणगुणसुहितार्थ इत्यत्र गुण इत्यनेन कृतः निषेधः
अनित्यः अस्ति, सर्वत्र न प्रवर्तते इति अत्र दीक्षितस्य आशयः। परन्तु अत्र न च न स्वीकृतमर्थगौरवम् इत्यत्र किरातार्जुनीये मल्लिनाथेन किञ्चित् भिन्नं स्पष्टीकरणं दीयते। न च न स्वीकृतमर्थगौरवम् इत्यत्र मल्लिनाथस्य व्याख्यां पश्यामश्चेत् तत्र किञ्चित् भिन्नं स्पष्टीकरणमस्ति। तत्रापि स्वीकृतमर्थगौरवम् इति शब्दः, अर्थगौरवम् इति शब्दः विद्यते। तत्र मल्लिनाथः किं वदति, ननु अर्थगौरवम् इत्यत्र कथं षष्ठी समासः पूर्णगुणसुहितार्थसदव्येतव्यसमानाधिकरणेन इति सूत्रेण प्रतिषेधः भवेत्। एंड देन ही सेज नैषः दोषः, अयं दोषः नास्ति। तत्र तेन किञ्चित् अन्यत् स्पष्टीकरणं दीयते। तत् स्पष्टीकरणम् आदौ वदामि, तदनन्तरं पुनरेकवारं व्याख्यानं पश्यामः। तत्र मल्लिनाथः किं वदति इति चेत्, गुणवाचकशब्दाः द्विधा वर्तन्ते इति सः वदति। केचन गुणवाचकशब्दाः गुणवतः पदार्थस्य विशेषणरूपेण अपि प्रयुज्यते। अयं विषयः पूर्वमपि अस्माभिः दृष्टः आसीत्। मधुरः इति शब्दः गुणरूपेण अपि प्रयुज्यते, तथा च गुणवाचकशब्दः गुणवतः निर्देशरूपेण, इत्युक्ते शर्करायाः, फलस्य, अपूपस्य वा विशेषणरूपेण अपि प्रयुज्यते। एतादृशाः शब्दाः ये गुणरूपेण अपि प्रयुज्यन्ते, शुक्लः वर्णः, नो चेत् गुणवतः निर्देशेण अपि स्वीक्रियन्ते, यतः दन्तस्यपि शुक्लः दन्तः इति निर्देशः। एतादृशानां शब्दानां विषये एव पूरणगुणसुहितार्थ इति निषेधः अस्ति। अन्ये ये शब्दाः गौरवम् इत्यस्मिन् विषये अस्माभिः दृष्टं, मान्द्यम् इत्यस्मिन् विषये दृष्टं, प्रमाणम् इत्यस्मिन् विषये दृष्टं, तदशिष्यं संज्ञा प्रमाणत्वात्, एते सर्वे गुणवाचकशब्दाः एतादृशाः न सन्ति। एतेषां विषये केवलं गुणस्य निर्देशः भवितुमर्हति, गुणवतः पदार्थस्य निर्देशः एतैः न भवति। शुक्ल इत्यनेन शुक्लः गुणः, नो चेत् दन्तः शुक्लः इति गुणवान् पदार्थः अपि निर्दिश्यते। परन्तु गौरवः इति शब्देन केवलं गुणः निर्दिश्यते, अर्थस्य गौरवः, अर्थः गौरवः इति न वद इति नोच्यते। एतादृशानां प्योर शुद्ध गुणवाचक शब्दानां विषये अयं निषेधः न प्रवर्तते। अतएव अर्थगौरवम् इत्यत्र शब्द प्राधान्यं, फलरसः इत्यादिषु सर्वेषु स्थलेषु षष्ठी तत्पुरुष समासः अवश्यं संभवति इति तस्य आशयः। परन्तु केषाञ्चन शुद्धगुणवाचकशब्दानां विषये अपि एतादृशः समासः न भवति। तद् भाष्ये स्पष्टीकृतमस्ति इति तेन अग्रे उच्यते। यथा बलाकायाः शौक्ल्यं, नो चेत् काकस्य कार्ष्ण्यम्, एतादृशेषु विरलेषु स्थलेषु, ओन्ली अ हैंडफुल ऑफ देम, षष्ठी तत्पुरुष समासः न भवति। वस्तुतस्तु शौक्ल्यं नो चेत् कार्ष्ण्यम् एतादृशाः शब्दाः शुद्धगुणवाचकाः शब्दाः सन्ति। शुक्ल इति उभयथा प्रयुज्यते, परन्तु शौक्ल्यम् इति तु शुद्धगुणवाचकः शब्दः। तस्य विषये अत्र अनेन सिद्धान्तेन, अनेन नियमेन षष्ठी तत्पुरुष समासः अवश्यं भवेत्, परन्तु तादृशाः प्रयोगाः न सन्ति, अतः तादृशः निषेधः कृतः अस्ति इति भाष्ये उक्तमस्ति। अतः बलाकायाः शौक्ल्यं, काकस्य कार्ष्ण्यम् इत्यादिषु स्थलेषु, इत्यादिषु केषुचन स्थलेषु अयं समासः न भवति। सः भिन्नः विषयः। सामान्यरूपेण तु कः नियमः इति चेत्, गुणः तथा च गुणवान् इत्येतयोः उभयोः निर्देशः येन शब्देन भवति तस्य विषये निषेधः, केवलं गुणस्य निर्देशः येन भवति तस्य विषये निषेधः न प्रवर्तते इति आशयः। तदेव तस्मिन् व्याख्याने मल्लिनाथेन उक्तं दृश्यते। इदानीम् अर्थस्य अवगमनं सरलरूपेण भवेत्। ये शुक्लादयः शब्दाः गुणे गुणिनि च वर्तन्ते, यथा शुक्लः पटः इति, पटस्य शुक्लम् इति भवेत्, टाइपिंग मिस्टेक, पठस्य शुक्लं शुक्लः पठः इति, तेषाम् एव अत्र निषेधात्, तेषां विषये एव अयं निषेधः। ये पुनः
स्वतः गुणमात्रवचनाः, प्योरली इंडिकेट द गुण एंड नॉट द पदार्थ। ये पुनः स्वतः गुणमात्रवचनाः, यथा गौरवं, प्राधान्यं, रसः, गन्धः, स्पर्शः इत्येतेषाम् अनिषेधात्, तेषां विषये अयं निषेधः न प्रवर्तते। तत्रापि केचन अपवादाः सन्ति। बलाकायाः शौक्ल्यम् इत्यादौ भाष्यकारस्य वचनाद् समासः न भवति, परन्तु एतादृशान् अपवादान् विहाय अयं सामान्यः नियमः इति अत्र मल्लिनाथेन उक्तम् अस्ति। तस्मिन् सन्दर्भे तेन अन्यः अपि कश्चन विषयः प्रोक्तः अस्ति। तत्र सः किं वदति, षष्ठी इत्यत्र इत्यस्मिन् सूत्रे तस्थैश्च गुणैः षष्ठी समस्यते इति वार्तिकमपि वर्तते। कः अर्थः? गुणवाचक शब्दैः सह षष्ठी तत्पुरुष समासः न भवति इति तु सामान्यः नियमः, परन्तु विशिष्ट गुणवाचक शब्दाः येषां निर्देशः तत्र तिष्ठति, तस्मिन् पदार्थे गुणः तिष्ठति, अनेन प्रकारेण यदि निर्देशः तस्य गुणस्य संभवति, तस्थैः गुणैः, तत्र विद्यमानः, तत्र तिष्ठति। सो सम गुणास माइट नॉट बी इनसाइड दैट ऑब्जेक्ट, परंतु ये गुणाः तत्र तिष्ठन्ति इति वक्तुं शक्यन्ते, तेषां विषये षष्ठी समासः अवश्यं भवति, निषेधः नैव प्रवर्तते। यत्र गुणः पदार्थे अविभक्तरूपेण तिष्ठति, तत्र षष्ठी तत्पुरुष समासः अवश्यं भवति इति आशयः। यथा चन्दनस्य गन्धः इत्यत्र गन्धः चन्दने अविभक्तरूपेण विद्यते। This avibhakta thing we also studied while talking about samasanta pratyayas for e pratyaya for the word gandha. So chandanasya gandhaha ityatra chandane avibhakta rupena gandha vidyate, chandana gandhaha iti prayogaha sambhavati. Patah drum, patahasya shabdaha, patah shabdaha अनेनैव प्रकारेण सः गौरवः अर्थे अवश्यं विद्यते, अविभक्तरूपेण विद्यते, अतः अर्थगौरवम् इति शब्दः इति समासः भवितुम् अर्हति इति तत्र मल्लिनाथेन उक्तमस्ति। अतः तत्र तस्मिन् व्याख्याने सः किं वदति, तस्थैश्च गुणैः षष्ठी समस्यते इति वचनात्। सो दिस इज अ डिफरेंट एक्सप्लेनेशन। एकं स्पष्टीकरणं किं दत्तमस्ति, गुणवाचक शब्दाः ये गुणवत् वाचक रूपेण अपि प्रयुज्यन्ते तेषां विषये एव निषेधः, अन्येषां विषये न निषेधः। किंच अपरं स्पष्टीकरणमपि तेन दीयते, तस्थैः गुणैः षष्ठी समस्यते इति वार्तिकं स्वीकृत्य तत्र बहुलम् अभियुक्त प्रयोग दर्शनात् एतादृशाः प्रयोगाः दृश्यन्ते इति स्वीकृत्य अर्थगौरव इति शब्दस्य साधुत्वम् अस्माभिः प्रतिपादयितुं शक्यते। अन्ते सः वदति, अत एव आह वामनः पत्र प्रीतिमादिषु गुणवचन समासः बालिश्यात् इति। इत्येकं सन्दर्भं झटिति पश्यामः। तत्र वामनस्य काव्यालङ्कारसूत्रेषु पञ्चमे अध्याये इदं सूत्रं वर्तते, पत्र प्रीतिमादिषु गुणवचनेन इति। तत्र तत्र किं व्याख्यानं वर्तते, पत्रपीतिमा, पक्ष्मालिपिङ्गलिमा इत्यादिषु षष्ठी समास प्रतिषेधः गुणवचनेन प्राप्तः, बालिशात् तु न कृतः इति अत्र तेन स्पष्टीकृतमस्ति। कः अर्थः, पत्रपीतिमा नो चेत् पक्ष्मालिपिङ्गलीमा इत्यादिषु शब्देषु षष्ठी तत्पुरुष समासः वस्तुतः न भवेत्। पूरणगुणसुहितार्थ इति तत्र निषेधः कृतः अस्ति। तथापि अत्र एतेषु उदाहरणेषु काव्येषु नो चेत् कुत्रचित् यः षष्ठी तत्पुरुष समासः कृता दृश्यते, सः बालिश्यात् इत्युक्ते मूढत्वात् कृतः अस्ति। पत्रस्य पीतिमा, द येलोनेस ऑफ द लीफ, पक्ष्माल्याः पिङ्गलीमा, द ब्राउननेस ऑफ एन eyelash इत्यत्र सर्वत्र पीतिमा इति गुणवाचक शब्दः, पिङ्गलीमा इति गुणवाचक शब्दः, परन् अतः अत्र
पूर्णगुणसुहितार्थ इत्यनेन तत्र समासस्य निषेधः प्रवर्तते, परन्तु तादृशः निषेधः न कृतः अस्ति, प्रत्यक्षरूपेण समासः कृतः अस्ति, तत्तु मूढत्वात्, द पर्सन डिड नॉट रिमेंबर द सूत्रम इति अर्थः। स्पष्टीकरणं पश्यामः। अत्र पूर्णगुण इत्यादि सूत्रेण गुणवाचिना षष्ठी समास प्रतिषेधः षष्ठी समास प्रतिषेधः प्राप्तः, स मौढ्यात् न कृतः इति तेन स्पष्टरूपेण उक्तमस्ति। एतादृशाः प्रयोगाः उचिताः न सन्ति इति उक्तमस्ति। तदनन्तरम् अग्रे सः वदति, परन्तु केचन पंडिताः एतादृशानां रूपाणाम् अपि साधुत्वं मन्यन्ते। ये पंडिताः अर्थगौरवम् इत्यत्र साधुत्वं मन्यन्ते, तादृशाः पंडिताः अत्रापि साधुत्वं मन्यन्ते। तेषां मतेन अत्रापि अर्थगौरवम् इति सदृशम् एव साधुत्वं भवितुम् अर्हति। तदेव अग्रे तेन स्पष्टीकृतमस्ति। अस्य सम्पूर्णरूपेण अध्ययनं भवतां लेखे न भवताम् अध्ययनार्थं नावश्यकम्, अतः वाक्यद्वयेन अत्र वदामि। सः किं वदति अत्र, येषां तु इत्युक्ते केचन वैयाकरणाः पत्रपीतिमा पक्ष्मालिपिङ्गलीमा इत्येतादृशानां शब्दानां साधुत्वम् इत्युक्ते तत्र समासः कृतः अस्ति, तस्य साधुत्वमेव अस्ति इति मन्यन्ते। ते कथं स्पष्टीकुर्वन्ति इति चेत्, गुणिनं गुणः आक्षिपति, the guni is being represented by the guna, and therefore it's not a pure guna, अतः समासः भवति इति किञ्चित् तत्र तैः स्पष्टीकरणं दीयते। नो चेत् उत्तरपदार्थ प्राधान्य इति शब्दः अस्ति। अस्मिन् शब्दे उत्तरपदार्थस्य प्राधान्यम् इत्यत्रापि तादृशः एव षष्ठीसमासः कृतः दृश्यते। अतः उत्तरपदार्थ प्राधान्यं, नो चेत् वर्तमान सामीप्यम् इति अन्यः शब्दः अस्ति। अस्मिन् शब्दे अपि वर्तमानस्य सामीप्यम् इत्यत्रापि गुणवाचक शब्देन सह समासः कृतः अस्ति। एतैः उदाहरणैः, नो चेत् एतेषाम् उदाहरणानां यथा साधुत्वं, तथैव अत्रापि साधुत्वम्। अन्ते किमस्ति, द होल दिस डिस्कशन व्हाट डज इट लीड टू, पूर्णगुणसुहितार्थ इत्यस्मिन् सूत्रे विद्यमानः गुण इति निषेधः इति प्रतिषेधः अनित्यः अस्ति। दैट इज द बॉटम लाइन। सो बेसिकली यू कलेक्ट वेरियस एग्जांपल्स वेयर शिष्टास हैव यूज्ड अर्थगौरवम, नो चेत् वर्तमान सामीप्यम, वर्तमान सामीप्यम इति पाणिनिना प्रयुक्तः शब्दः अस्ति। उत्तर पदार्थ प्राधान्यम इति शब्दः, नो चेत् संज्ञा प्रमाणत्वात् इति शब्दः। एते सर्वे शब्दाः शिष्टैः पाणिनिना स्वयमेव भाष्यकारेण वार्तिककारेण वा प्रयुक्ताः सन्ति। एतेषु गुणवाचिना शब्देन सह तत्र समासः कृतः दृश्यते। अतः गुणः इति निषेधः तत्र सम्पूर्णरूपेण अनित्यः अस्ति इति अत्र अन्ते निर्णयः। तदेव तत्र मल्लिनाथेन अपि तस्मिन् व्याख्याने उक्तमस्ति। अत एव आह वामनः पत्रप्रीतिमादिषु गुणवचन समासो बालिश्यात् इत्यत्र सर्वत्र एकं चिन्तनं तु समासः मौढत्वात् कृतः, अपरं वचनं तु कथञ्चित् सूत्रस्य अनित्यत्वं स्वीकृत्य तस्य समर्थनं कर्तुं शक्यते इति आशयः। अनेन प्रकारेण अस्मिन् पाठे अर्थगौरवम् इति शब्दं स्वीकृत्य तत्र षष्ठीसमासस्य निषेधः कथं प्रवर्तते, तस्य अनित्यत्वं च कथम् अस्ति इत्यस्मिन् विषये विस्तरेण चर्चा कृता वर्तते। अत्रैव भवतां पुस्तके विद्यमानः 81-शततमः पाठः समाप्तः। So there is a question over here. Akasha Raktima, can that be justified like Chandana Gandha? So I think it can be justified like Chandana Gandha, but you need to see if that particular word is used anywhere. But I think yes, like Chandana Gandha, it is there all the way within, so you cannot separate it out. अतः तस्य स्पष्टीकरणम् अवश्यं शक्यं कर्तुं शक्यते। तत्र कश्चन प्रश्नः अस्ति, आनन्देन तथा सानन्दम् इत्येतयोः पदयोः मध्ये कः भेदः इति। तत्र क्रियाविशेषणानां विषये किञ्चित् चिन्तनं कुर्मश्चेत् अस्माभिः किं ज्ञायते, क्रियाविशेषणानि बहुत्र तृतीया विभक्तिरूपेण प्रयुज्यन्ते। यथा सः वेगेन गच्छति,
सः वेगेन लिखति, नो चेत् द्वितीया विभक्तिना सह अपि तत्र प्रयोक्तुं शक्यन्ते। सः शीघ्रं गच्छति, मन्दं गच्छति, शान्तम् अस्ति, मन्दं लिखति अनेन प्रकारेण। तत्र तृतीया विभक्त्या प्रयोगः यत्र भवति तत्र कः अर्थः? द्वितीयया विभक्त्या यत्र प्रयोगः भवति तत्र कः अर्थः? सामान्यरूपेण तु भाषायां सरलरूपेण समानरूपेणैव तयोः अर्थः अस्माभिः स्वीक्रियते, परन्तु शाब्दबोधे in a branch of Vyakarana where deep attention is paid to the very fine meaning of the words, तत्र आनन्देन गच्छति तथा सानन्दं गच्छति इत्येतयोः मध्ये कश्चन भेदः अस्ति इति उक्तम् अस्ति। कीदृशः भेदः इति चेत् गमनक्रिया अस्ति, तत्र अस्याः क्रियायाः अंशद्वयं वर्तते, व्यापारः इति एकः, फलम् इति अपरम्। तत्र व्यापारस्य निर्देशार्थम् आनन्देन इति तृतीयान्तं पदं भवति। इत्युक्ते आनन्देन गच्छति इत्युक्ते यानचालनादि व्यापारे आनन्दः अस्ति इति आशयः, परन्तु सानन्दं गच्छति इत्युक्ते ग्रामप्राप्तौ आनन्दः अस्ति, उत्तरदेशसंयोगे आनन्दः अस्ति। So it is like saying the journey was relaxing or the final destination is relaxing, or the journey makes me happy versus the final destination makes me happy. तादृशः भेदः आनन्देन वर्सेस् सानन्दः इत्येतयोः मध्ये वर्तते इति अत्र निर्दिष्टमस्ति। तत्र अपरः प्रश्नः सहायकः, लेट् मी गो टु दैट पर्टिक्युलर स्लाइड। सहायक प्राध्यापकः सह प्राध्यापकः, अत्र कीदृशः समासः? कर्मधारय समासः। सहायकः प्राध्यापकः, अत्र कर्मधारय समासे सहायक इत्यस्य बहुलं सह आदेशे कृते रूपं सिद्ध्यति इत्येव तत्र उत्तरम्। अत्र कश्चन एकः प्रश्नः अस्ति, रामः सानन्दः अस्ति इति साधुपदं वा? अवश्यं साधुपदं। So I actually showed this a few slides ago. Let's see. अत्र अस्ति किल, रामः सन्तोषेण सह अस्ति, ससन्तोषः अस्ति। रामः ससन्तोषः अस्ति इति वक्तुं शक्यते, तथैव रामः सानन्दः अस्ति इति अपि वक्तुं शक्यते। अयं बहुव्रीहिसमासः। तत्र आनन्देन इत्यत्र तु समासः नास्ति, सानन्दम् इत्यत्र अव्ययीभावसमासः, सानन्दः इत्यत्र तु बहुव्रीहिसमासः इति एव भेदः। परन्तु रामः सानन्दः अस्ति इत्युक्ते आनन्देन सह वर्तते, तेन सहेति तुल्ययोगे इति तत्र सिद्धि अवश्यं भवति। अत्र कश्चन प्रश्नः अस्ति, व्हाट इज द डिफरेंस बिटवीन उपसर्जन एंड गौण? सो समास प्रक्रियायां सामान्य रूपेण उपसर्जनम इत्युक्ते अप्रधानं, तस्यैव गौण इति अर्थः भवति। सो सामान्य भाषायां उपसर्जन तथा गौण इत्येतयोः पदयोः अर्थः समानः। तत्र समास प्रकरणे अष्टाध्याय्याम् उपसर्जन इति एका संज्ञा अपि वर्तते, प्रथमा निर्दिष्टं समास उपसर्जनम् इति सूत्रं, तत् किञ्चित् भिन्नं। So actually this upasarjana word is very weird. It is used to indicate a non-pradhana pada in a samasa. At the same time, in the samasa prakriya of Ashtadhyayi, upasarjana word has been used as a technical term with a different meaning. So the word upasarjana is overloaded. Looking at the context, you have to understand the meaning. Sometimes it will mean apradhana, which is same as gauna. Some other times it will mean prathama nirdishtam samasa upasarjanam इत्यनेन सूत्रेण पाठितः उपसर्जन शब्दः इति तस्य अर्थः तेषु स्थलेषु भवति।